कौशिकान् कुलगुरून् वंदे महायोगिनः। ओम अस्मद्गुरुभ्यो नमः। ओम अस्मत्परमगुरुभ्यो नमः। ओम अस्मत्परमेष्ठिगुरुभ्यो नमः। ओम अस्मत्सर्वगुरुभ्यो नमः। शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। यस्य द्वरदवक्त्राद्याः पारिषद्याः परशतं विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये। हरिः ओं तत्सत्। श्री गोविंद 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 अस्य श्री भगवतः महापुरुषस्य विष्णोः आज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्धे श्री श्वेतवराहकल्पे वैवस्वतमन्वन्तरे अष्टाविंशतितमे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतखण्डे मेरोः दक्षिणे पार्श्वे अस्मिन् वर्तमाने व्यावहारिक प्रभवादि षष्ठिसंवत्सराणां मध्ये श्री विश्वावसुनाम संवत्सरे उत्तरायणे वसंत ऋतौ चैत्रमासे शुक्लपक्षे षष्ठ्यां शुभतिथौ बृहस्पतिवासरयुक्तायां रोहिणी नक्षत्रयुक्तायां श्रीविष्णुयोग श्रीविष्णुकरण शुभयोग शुभकरण मंगुण सकल विशेषण विशिष्टायाम् अस्यां षष्ठ्यां शुभतिथौ श्री भगवतः श्री वासुदेवस्य दिव्याज्ञया श्री वासुदेव प्रीत्यर्थम् अस्य देवदेवस्य भगवतो वासुदेवस्य श्री भूमनीला पद्मावती नायिका समेत श्री श्रीनिवास स्वामी सन्निधौ अस्याः देवदेव्याः भगवत्याः श्री पद्मावती महालक्ष्म्याः प्रीत्यर्थं राजराष्ट्राभिवृद्ध्यर्थं लोकक्षेमार्थं कल्याण उत्सवानिकि समर्पिंచుకున్న ఉభయదాతలు మీ గోత్రం పేరు నక్షత్రం మీ శ్రీమతి యొక్క పేరు నక్షత్రము మరియు మీ పిల్లల యొక్క పేరు నక్షత్ర రాశిని మనసులో స్మరించుకోవలసిందిగా కోరుచున్నాం. आयुः आरोग्य ऐश्वर्याणाम् अभिवृद्ध्यर्थं धर्मार्थ काम मोक्ष चतुर्विध फल पुरुषार्थ सिद्ध्यर्थं राजद्वारे राजमुखे सर्वकार्यानुकूल सिद्ध्यर्थं अरोग दृढगात्र वज्र शरीरता सिद्ध्यर्थं श्री पद्मावती महालक्ष्म्याः परिपूर्ण कृपा कटाक्ष सिद्ध्यर्थं श्रीपांचरात्र भगवत् शास्त्र मार्गेण कल्याण महोत्सवम् आचार्य मुखेन करिष्ये. श्री पद्मावती प्रीयतां प्रीयतां भगवती पद्मावती. मंगलवाद्यम.
स्याकरेष्ठोऽग्नये त्वाजुष्टं प्रोक्षामि यदिरसि बर्हिषे त्वाजुष्टां प्रोक्षामि बर्हिरसि श्रुभ्यस्त्वाजुष्टं प्रोक्षामि आदित्यै व्युन्दनमसि विष्णोस्त्वपोऽसि पूर्णं व्रतसं त्वासृणामि स्वासस्था देवेभ्यः भूपतये स्वाहा भुवनपतये स्वाहा भूतानां पतये स्वाहा गन्धर्वस्त्वाहा विश्वावसुपरे दधातु विश्वस्य वृष्ट्यै यजमानस्य परिधिरस्य अग्निर्लेलितः इन्द्रस्य बाहुरासि दक्षिणो विश्वस्यारेष्ट्यै यजमानस्य परिधिरस्य अग्निर्लेलितः मित्रावरुणोत्तरतः परे धत्तां ध्रुवेण धर्माणा विश्वस्यारेष्ट्यै यजमानस्य परिधिरस्य अग्निर्लेलितः वेतिहोत्रं वागवेद्युमन्तग्नसमे धीमहि अग्ने बृहन्तामध्वरे समेदासि सूर्यस्त्वा पुरस्तात् पातु कस्याश्च दभिषस्त्यै सवेतुर्बाहोस्थाः ऊर्णं मृदसं त्वासृणामि स्वासस्थं देवेभ्यः त्वावसवो रुद्रा आदित्याः सदन्तो घृताच्चसि जुहोर्नामसेदं प्रियेण धाम्ना प्रिये सदसि सेदा घृताच्च स्योपभ्रन्नामसेदं प्रियेण धाम्ना प्रिये सदसि सेदा घृताच्च ध्रुवानामसेदं प्रियेण धाम्ना प्रिये सदसि सेदा प्रियेण धाम्ना प्रिये सदसि सेदा ध्रुवा आसदं वृष विष्णु पाहि यज्ञं पाहि यज्ञपादिं पाहि मां यद्यन्यम् अग्ने वाजजित्वाजं त्वा सरिष्यन्तं वाजजितज्ञसम्मार्ज्मे नमो देवेभ्यः स्वधा पितृभ्यः स्वयमे मे भूयास्तम् अस्कन्नमद्याद्यं देवेभ्यः सम्भृयासम् अग्रेणा विष्णो मा त्वा वक्रमिषं वसोमते मग्नते छायामुपस्थेषं विष्णो स्थानमसे यद इन्द्रो वीर्यमकृणोदोर्ध्वोध्वर आस्थात् अग्नेवेर्होत्रं वेद्योत्यम् अवदान्वाद्या वा पृथिवे अवत्वन्द्या वा पृथिवे स्विष्टकृद्देवेभ्य इन्द्र आद्येन हविषा भूत् स्वाहा संज्योतिषा ज्योतेः अत्र पितरो मादयध्वं यथा भागमावृषायध्वाम् अमे मदन्त पितरो यथा भागमावृषायिषता
उपाहोता पृथिवे मातोपमां पृथिवे माता वायताम् अग्निराग्नेद्रात् स्वाहा उपाहोतो द्योष्पितोपमां द्योष्पिता वायताम् अग्निराग्नेद्रात् स्वाहा मयेदमिन्द्रायन्द्रियं दधात्वस्मान् रायो मघवाडस्य चन्दाम् अस्माकज्ञसन्त्वासिषः सत्यानस्सन्त्वासिषाः अग्ने वाजजिद्वाजं त्वा सस्रवाज्ञसं वाजजितज्ञसं मार्जिमे देवासवितरेतं त्वा वृणते बृहस्पतिं ब्रह्माणम् तदहं मनसा प्रब्रावीमि मनो गायत्र्यै गायत्रे तृष्टुभे तृष्टुब्जगत्यै जगत्यनष्टुभे अनष्टप्रजापतये प्रजापतिर्विश्वेभ्यो देवेभ्यः बृहस्पतिर्देवानां ब्रह्माहं मनुष्याणां भूर्भुवः स्वर्निरस्तः पाप्मेदमहं बृहस्पते सदसि दामे नेत्रस्य त्वा चक्षुषा प्रत्यक्षे देवस्य त्वा सवितुः प्रासावेश्विनोर्बाहुभ्याम् ओष्णोहस्ताभ्यां प्रतिगृह्णामि पृथिव्यास्त्वा नाभौ सादयाम्यदित्या उपस्थे देवस्य त्वा सवितुः प्रासावेश्विनोर्बाहुभ्यां पोष्णाहस्ताभ्याम् आदधेग्नेष्ट्वास्येन प्राश्नामि बृहस्पतिर्मुखेन या अप्सन्दर्देवतास्था इदग्नेशमयन्तो स्वाहा कृतं जठरमिन्द्रस्य गच्छा घसिना मे मा संवृद्धा ऊर्ध्वं मेनाभेसेदा इन्द्रस्य त्वा जठरे साधयामि प्रजापतिर्भागोऽस्योर्जस्वान् पयस्वान् प्राणापानौ मे पाहि समानौ व्यानौ मे उदानौ व्यानौ मे पाहि ऊर्गस्योर्जमयध्यक्षेतिरसे मामे श्रेष्ठा अमुत्रामुष्मे लोकैः च येषा ते अग्ने समित्तया वर्धस्व चाचप्यायस्व वर्धिषेमहे च वयमाचप्यासिषेमहे एतत्ते देवसवितर्यज्ञं प्राहुर्बृहस्पतये ब्रह्मणे तेन यज्ञवतेन यज्ञपात्यन्तेन मामा वा मनो ज्योतिर्जुषतामाद्यस्य बृहस्पतिर्यज्ञमिमं दानोतो अरेष्टं यज्ञसमिमं दधातु विश्वे देवास इह मादयन्तावो
प्रतिष्ठा अग्ने सोमयोरुज्येति मनोर्जेषं वाजस्य मा प्रसवेन प्रोहामे अग्ने सोमौ तमपनुदतां योऽस्मान् वेष्टयञ्च वयं विष्मः विष्मो वाजस्येनं प्रसवेनापोहामि इन्द्राग्न्योरुज्येति मनोर्जेषं वाजस्य मा प्रसवेन प्रोहामे इन्द्राग्ने तमपनुदतां योऽस्मान् वेष्टयञ्च वयं विष्मो वाजस्येनं प्रसवेनापोहामे वसुभ्यस्त्वा रुद्रेभ्यस्त्वादित्येभ्यस्त्वा सञ्जानाधान्या वा पृथिवे मित्रावरुणो त्वा वृष्ट्या पदाम् व्यन्तवयोरिप्तोरिहानामरुतां पृषदेङ्गच्छा वसा पृष्णग्भूत्वा दिवं गच्छ ततो न वृष्टिमावः चक्षुष्पासि चक्षुर्मे पाहि यं पारधिं पर्यदद्धा अग्ने देव पनिर्गुह्यमानः तन्ता एतमनुजोषं भराम्येषणे त्वदापचेतयादै अग्ने प्रियं पाथोपेतम् सग्श्रवभागास्थेषा बृहन्तः प्रस्तरेष्टा पारिदयश्च देवोः इमां वाचमभिविश्वे गृणन्ता आसद्यास्मिन् बर्हिषे मादयध्वग् स्वाहा पाट् घृता चेस्तो धुर्योपातग् सुम्नेस्थस्वम्ने मा धत्तम् अग्नेः दब्धायोषितमपाहि मादित्यो पाहि प्रसिद्ध्यै पाहि दुरेष्ट्यै पाहि दुरात्मन्यै अविषन्नपितं कृणो सुषधायो नो स्वाहा वाट् अग्नये संवेशपातये स्वाहा सरस्वत्यै यशो भगिन्यै स्वाहा ओलो घाले मोसाले यच्चसोर्पासिश्लेष दृशदि यत्कपाले पुत्रशो विप्रशः सञ्जोमि सत्याः सन्तो यजमानस्य कामा स्वाहा आप्यायतां ध्रुवा हविषा घृतेन यज्ञं यज्ञं प्रते देवयद्भ्यः सूर्याय ओदो आदित्या उपस्थ उरुधार पृथिवी यज्ञ अस्मिन् देवा गातवेदो गातमित्वा गातमेता मनसस्पत इमं एव यज्ञज्ञ स्वाहा पादे दाः संबर्हिरङ्गाग् हविषा घृतेन समा दित्यैर्वसुभिः सम्मरुद्भिः समिन्द्रो विश्वदेवेभिरन्ता दिव्यन्नभो गच्छतु यत्स्वाहा कस्त्वा विमुञ्चति सत्त्वा विमुञ्चति कस्मै त्वा विमुञ्चति तस्मै त्वा विमुञ्चति पोषाय रक्षसा
भागोऽसि वेषोऽस्व्यपवेषोद्वेषतो ग्रीवा उपावेविद्धि वेषा अग्ने सुभगधारयेह क्रुद्धा कर्मण्या अनापायिनो यथासम् यः मित्वा सुभगसौभागाय पुरोतमम् पुरोहोतश्रवश्यन् संवर्चसा पयसा सन्तनुभिरगन् महिमनसा सज्ञशिवेन त्वष्टा स्वदत्रो विदधातुरायो नो मार्ष्ट तन्वो यद्विलिष्टाम् यज्ञसञ्जात उपचा शिवे मे सन्दिष्टस्वारिष्टे मे सन्दिष्टस्व स्विष्टे मे सन्दिष्टस्व विष्णुर्व्यक्रगस्तजागतेन छन्दसा ततो निर्भक्तः योऽस्मान् वेट्टि यञ्च वयं विष्मः अन्तरिक्षे विष्णुर्व्यक्रगस्तत्रेष्टोभेन छन्दसा ततो निर्भक्तः योऽस्मान् वेट्टि यञ्च वयं विष्मः पृथिव्यां विष्णुर्व्यक्रगस्तगायत्रेण छन्दसा ततो निर्भक्तः योऽस्मान् वेट्टि यञ्च वयं विष्मः अस्मादन्नादस्य प्रतिष्ठाय अगन्मस्वाहा सञ्जातेषा भूमा स्वयंभोरसि श्रेष्ठो रश्मिर्वर्चोदासि वर्चो मे देहि वृत्रस्य कणेन कासि चक्षुर्दासि चक्षुर्मे देहि चित्पतिर्मा पुनातु वाक्पतिर्मा पुनातु देवो मा सविता पुनात्वच्छद्रेण पवित्रेण सूर्यस्य रश्मिभिः तस्य ते पवित्रपते पवित्रपोतस्य यत्कामः पुनेतच्छकेयम् आवो देवास ईमहे वामं प्रायध्यध्वरे आवो देवास आशिषो यज्ञियासो हवामहे स्वाहा यज्ञं मनसा स्वाहोरोरन्तरिक्षात् स्वाहा द्यावा पृथिवीभ्यः स्वाहा वाताधारभ्यः पृथिव्यां विष्णुर्व्यक्रगस्तगायत्रेण छन्दसा ततो निर्भक्तः योऽस्मान् वेट्टि यञ्च वयं विष्मः अस्मादन्नादस्य प्रतिष्ठाय अगन्मस्वाहा सञ्ज्योतिषा भूमा स्वयंभोरसि श्रेष्ठो रश्मिर्वर्चोदासि वर्चो मे देहि सूर्यस्यावृतमन्वावर्ते अग्ने गृहपते सुगृहपतिरहं त्वया गृहपत्या भूयासम् सुगृहपतिस्त्वं मया गृहपत्या भूयाः अस्थोरिणो गार्हपत्यानि सन्तु शतग्रहिमाः दिग्मानानस्तेजसा सज्ञसि साधिसूर्यस्य मृतमन्वावर्ते
उर्विष्णो विक्रमस्वरुक्षयाय नस्कृधि घृतं घृतयो न पिबप्रप्रायज्ञपाद्यन्तिरा ततोऽसि तन्तोरस्य नो मादनुः अस्मिन् यज्ञस्याज्ञसाधुकृत्यायामस्मिन्नन्यस्मिन् लोके इदं मे कर्मेदं वीर्यं पुत्रो न सन्तानोतो अग्ने व्रतपते व्रतमाचारिषं तदशकन्दन्मे राधि इदमहंय एवास्मि स एवास्मि अग्नये कव्यवाहनाय स्वाहा सोमाय पितृमते स्वाहा अपाहता असोरा रक्षाज्ञशिवेतिषदाः ये रूपाणि प्रतिमुञ्चमाना असोराः सन्तः स्वधया चरन्ते परापुरो निपुरो ये भरन्त्यग्निष्टान् लोकात् प्रणोदात्यस्मात् अत्र पितरो मादयध्वं यथा भागमावृषायध्वम् अमे मदन्त पितरो यथा भागमावृषा इषता नमो वः पितरः सुष्माय नमो वः पितरस्तपसे नमो वः पितरो यज्जीवन्तस्मै नमो वः पितरो रसाय नमो वः पितरो घोराय मन्यवे स्वधायैव पितरो नमः एतद्वः पितरो वासो गृहान्न पितरो दत्तः उदायुषास्त्वायुषोत्पर्जन्यस्य धामभिः उदस्थममृताम् अनो अधत्त पितरो गर्भं कौमारं पुष्कारस्रजम् यथेह पुरुषो सात्र ऊर्जं वन्दे घृतं पयः कीलालं परिश्रुतं स्वधास्थ तर्पयत मे पितॄन् समेधाग्न्यन्दो वस्यत घृतैर्बोधयत तिथिम् अस्मिन् हव्याजो होतना सुसामेधाय शोचिषे घृतं तीव्र जुहोतना अग्नये जातवेदसे तन्त्वा समेद्भिरङ्गिरो घृतेन वर्धयामसि बृहच्चोचाय विष्ठ्या उपत्वाग्नहविष्मातेर्घृता चेर्यन्दो हर्यत जुषस्व समेधो मम भूर्भुवस्वर्ग्यौरिव भूम्ना भूमिरिव वरिम्ना तस्यास्ते पृथिवीदेव यजने पृष्ठेऽग्निमन्नादमन्ना यायादधे आयङ्गो पृष्णेरक्रमेदसादन्मातरं पुरः पितरं च प्रयन् स्वाहा अन्तश्चारतिरोचनास्य प्रणोदपानदी यज्ञन्महिषो दिवम् तृज्ञशब्दमभिराजति वाक्पादङ्गाय धीयते
अग्निज्योतिषं त्वा वायुमतीं प्रणवतीं स्वर्गायोपदधामि भास्वतीम् अग्निर्ज्योतिर्ज्योतिरग्नि स्वाहा
सहस्रकेत प्रभानाभान् सम्भान् ज्योतिष्मागस्तेजस्वानाथमगस्तपन्नमितपन्न रोचनो रोचमान शोभन शोभमान कल्याणः
अग्निज्योतिषं त्वा वायुमतीं प्राणवादीं स्वर्गाग्स्वर्गयोपदधामि भास्वतीम् अग्न्योतिर्ज्योतिरग्निस्वाहा सूर्यज्योतिषं त्वा वायुमतीं प्राणवादीं स्वर्गाग्स्वर्गयोपदधामि भास्वतीम् सूर्योज्योतिर्ज्योतिस्सूर्यस्वाहा सजोर्देवेन सवित्रा सजोरात्रेन्द्रवत्या जुषाणो अग्निर्वेद स्वाहा सजोर्देवेन सवित्रा सजोरुषसेन्द्रवत्या जुषाणः सूर्यो वेद स्वाहा इदं विष्णुर्विचक्रमे त्रिदनि ददे पदं समोढमस्य पगुं सुरे सप्तते अग्ने समिधः सप्त जिह्वा सप्त ऋषयः सप्तधाम प्रियाणि सप्तहोत्राः सप्तधात्वा यजन्ति कृतेन स्वाहा ॐ पूर्णाहुतिमुत्तमां जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् स्वाहा వచ్చెను అలమేలు మంగ ఈ పచ్చల కడియాల పణతి చలంగ వచ్చెను అలమేలు మంగ ఈ పచ్చల కడియాల పణతి చలంగ వచ్చెను అలమేలు మంగ ఈ పచ్చల కడియాల పణతి చలంగ వచ్చెను అలమేలు మంగ వచ్చెను అలమేలు మంగ చేది విడీలు పూని బంగారు చేది విడీలు పూని శృంగారవతులు వేవేలో రాగా బంగారు చేది విడీలు పూని శృంగారవతులు వేవేలో రాగా రంగైన విల్జామరలు రంగైన విల్జామరలు వీవా మాంగళ్యలీల సొంపగు జవరాలు మాంగళ్యలీల సొంపగు జవరాలు వచ్చెను అలమేలు మంగ ఈ పచ్చల కడియాల పణతి చలంగ వచ్చెను అలమేలు మంగ
विना वेङ्कटेशं ननाथो ननाथः सदा वेङ्कटेशं स्मरामि स्मरामि हरे वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ